हाथ में जल लेकर के विनियोग करेंगे। ओम अस्य श्री गोपाल सहस्रनाम स्तोत्र मंत्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्री गोपालो देवता कामो बीजं माया शक्तिः चन्द्रः कीलकं श्री कृष्ण चंद्र रूप संतान फल प्राप्तये श्री गोपाल सहस्रनाम स्तोत्र पाठे विनियोगः। इसके पश्चात में करन्यास और हृदयन्यास करें। अपने हाथों को स्पर्श करते हुए अपनी उंगली से सर्वप्रथम अंगुष्ठ को स्पर्श करें, फिर अंगूठे से उंगलियों को स्पर्श करते हुए ये मंत्र पढ़ें। ओम क्लाम अंगुष्ठाभ्याम नमः, ओम क्लीं तर्जनीभ्याम नमः, ओम क्लूं मध्यमाभ्याम नमः, ओम क्लैं अनामिकाभ्याम नमः, ओम क्लौं कनिष्ठिकाभ्याम नमः, ओम क्लह करतल पृष्ठाभ्याम नमः। इसके पश्चात में हृदयादिन्यास करें। अपने हृदय, सिर, शिखा, अपने बाहु और नेत्र आदि को स्पर्श करते हुए ये मंत्र पढ़ें। ओम क्लां हृदयाय नमः, ओम क्लीं शिरसे स्वाहा, ओम क्लूं शिखायै वषट्, ओम क्लीं कवचाय हुं, ओम क्लौं नेत्रत्रयाय वषट्, ओम क्लह अस्त्राय फट। और इसके पश्चात में भगवान का ध्यान करेंगे। कस्तूरी तिलकं ललाट पटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणि फुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्यांगभूषं भजे। और इसके पश्चात में श्री गोपाल सहस्त्रनाम स्तोत्र का बड़े ही आदर और भक्ति भावना के साथ मन में एक सुंदर यशस्वी भगवान के स्वरूप पुत्र की कामना को लेकर के इस पाठ का आरंभ करें। ओम अथ श्री गोपाल सहस्रनाम स्तोत्रम्। ओम क्लीमदेवः कामदेवः कामबीजशिरोमणि श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतो मुखः आदिकर्ता महाकर्ता महाकालप्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुहुर्भर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरी प्रियकारकः कमलामुखलोलाक्षः पुण्डरीकशुभावः दुर्वासाः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दीप्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधः कलङ्करहितश्चन्द्रो बिम्बाश्यो बिम्बसत्तमा मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्मदमर्दनः सहस्राक्षपुरी भेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलारातिप्रपूजकः कुमारिवरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधिः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः। वृन्दापतिः कुलं ग्रामी धामी ब्रह्म सनातनः। रेवतीरमणो रामश्चञ्चलरुलोचनः। रामायणशरीरोऽयं रामो रामः श्रियपतिः। शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः। राधा राधयितो राधी राधा चित्तप्रमोदकः। राधारतिसुखोपेतो राधा मोहनतत्परः। राधावशीकरो राधा हृदयाम्भोजषट्पदः। राधालिङ्गनसम्मोहो राधा नर्तनकौतुकः। राधा सञ्जातसम्प्रीतो राधा कामफलप्रदः। वृन्दापतिः कोकनिधिः कोकशोकविनाशकः। चन्द्रापतिश्चन्द्रपतिश्चण्डकोदण्डभुञ्जनः। रामो दाशरथी रामो भृगुवंशसमुद्भव। आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः। वृषभानुर्भवो भावः काश्यपिः करुणानिधि। कोलाहलो हली हाली हली हलधरप्रियः। राधामुकाब्जमार्तण्डो भास्करो रविजो विधु। विधिर्विधाता वरुणो वारुणो वारुणिप्रियः। रोहिणी हृदयानन्दो वसुदेवात्मजो बलिः। नीलाम्बरो रोहिणेयो जरासन्धवधो मलः। नागो नवाम्भो विरुदो वीरहा वरदो बलिः। गोपथो विजयी विद्वान् क्षिपिविष्टसनातनः। परशुरामवचोग्राही वरग्राही शृगालः। दमघोषोपदेष्टा च रथग्राही सुदर्शनः। वीरपत्नी यशस्त्राता जराव्याधिविघातकः। द्वारकावासतत्त्वज्ञो हुताशनवरप्रदः। यमुनावेगसंहारी नीलाम्बरधरः प्रभु। विभूषराशनो धन्वी गणेशो गणनायक। लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशनः। वामनो वामनीभूतो वामनो वामनारुह। यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः। उलूखली महामानो दामबद्धावैषमीं। भक्तानुकारी भगवान् केशवोचलधारक। एषिहा मधुहा मोही वृषासुरविघातक। अघासुरविनाशी च पूतना मोक्षदायक। कुब्जा विनोदी भगवान् कंसमृत्युर्महामखी। अश्वमेधो वाजपेयो गोमेधो नरमेधवान्। कन्दर्पकोटिलावण्यश्चन्द्रकोटिसुशीतलः। रविकोटिप्रतीकाशो वायुकोटिमहाबलः। ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः। कमलीकमलाक्षश्च कमलामुखलोलुपः। कमलाव्रतधारी च कमलावपुरन्दरः। सौभाग्यधिकचित्तोऽयं महामायी मदोत्कटः। तारकारी सुरत्राता मारिचक्षोभकारकः। विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः। लङ्काधिपकुलध्वंशी विभीषणवरप्रदः। शीतानन्दकरो रामो वीरो वारिधिबन्धनः। खरदूषणसंहारी शाकेतपुरवासनः। चन्द्रावलीपतिकूलः केशिकंशवधोमरः। माधवो मधुहा माध्वी माध्विको माधवो मधु। मुञ्जाटवीकाहमानो धनुष्कारी धरात्मज। वंशीवटविहारी च गोवर्धनवनाश्रय। तथा तालवनोद्देशी भाण्डीरवनशङ्खः। तृणावर्तकथाकारी वृषभानुसुतापतिः। राधाप्राणसमो राधावदनाब्जमधुव्रतः। गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः। क्रीडाकमलसन्दोहो गोपिकाप्रीतिरञ्जनः। रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुः। कामः कामारिभक्तोऽयं पुराणपुरुषः कविः। नारदो देवलो भीमो बालो बालमुखाम्बुज। अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनि। ऋषभः पर्वतो ग्रामो नदीपवनवल्लभ। पद्मनाभसुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः। गणानां गणकर्ता च गणेशो ग्रहिलो ग्रही। गणाश्रयो गणाध्यक्ष क्रीडे कृतजगत्त्रयं। यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभो धुरी। भ्रमरः कुन्तली कुन्ती श्रुतरक्षी महामक्षी। यमुनावरदाता च काश्यपस्य वरप्रदः। शङ्खचूडवधोद्दामो गोपीरक्षणतत्परः। पाञ्चजन्यकरो रामो त्रिरामो वनजो जयः। फाल्गुनः फाल्गुनसखो विराधवदकारक। रुक्मिणीप्राणनाथश्च सत्यभामा प्रियङ्कर। कल्पवृक्षो महावृक्षो दानवृक्षो महाफल। अंकुशो भूशुरो भामो भामको भ्रामको हरिः। सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः। प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभु। महाधनो महावीरो वनमाला विभूषणं। तुलसीदाम शोभाढ्यो जालंधर विनाशनं। शूरशूर्योऽमृतण्डश्च भास्करो विश्वपूजिता। रविस्तमोहा वह्निश्च वाडवो वडवानल। दैत्यदर्पविनाशी च गरुडो गरुडाग्रज। गोपीनाथो महानाथो वृन्दानाथो वरोधक। प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपति। गंगा च यमुनारूपो गोदा वेत्रवती तथा। कावेरी नर्मदा ताप्ती गंडकी सरयुस्तथा। राजसस्तामसः सत्त्वी सर्वांगी सर्वलोचनः। सुधामयो मृतमयो योगिनी वल्लभः शिव। बुधो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णु सचीपति। वंशी वंशधरो लोको विलोको मोहनाशनां। रवरावो मुरवो रावो बालो बालः बलाहक। शिवो रुद्रो नलो नीलो लाङ्गुलीलाङ्गलाश्रय। पारदः पावनो हंसो हंसारूढो जगत्पति। मोहिनी मोहनो माया महामायी महामखी। वृषो वृषाकशिः कालः काली दमनकारकः। कुब्जा भाग्यप्रदो वीरो रजकक्षयकारक। कोमलो वारुणो राजा जलजो जलधारक। हारकः सर्वपापघ्नः परमेष्टि पितामहः। खङ्गधारी कृपाकारी राधा रमण सुन्दरः। द्वादशारण्यसम्भोगी शेषनागफणालयः। कामश्याम सुखश्रीद श्रीपति श्रीनिधिकृति। हरिर्हरो नरो नारो नरोत्तम ईशुप्रिय। गोपाली चित्तहर्ता च कर्ता संसारतारकः। आदिदेवो महादेवो गौरी गुरुरनाश्रय। साधुर्माधुर्विधुर्धाता त्राता क्रूरपरायण। रोलम्बी च हयग्रीवो वानरारिर्वनाश्रय। वनं वनी वनाध्यक्षो महावैद्यो महामुनि। श्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः। गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रिय। वर्धन्यो वर्धनो वर्धी वार्धिन्यः सुमुखप्रियः। वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रिय। गोपालरमणी भर्ता शाम्बकुष्ठविनाशनं। रुक्मिणीहरणप्रेम प्रेमी चन्द्रावलीपति। श्रीकर्ता विश्वभर्ता च नरो नारायणो बलि। गणो गणपतिश्चैव दत्तात्रेयो महामुनि। व्यासो नारायणो दिव्यो भव्यो भावुकधारकः। स्वश्रेयशं शिवं भद्रं भावुकं भविकं शुभं। शुभात्मकः शुभशास्ता प्रशास्ता मेघनादः। ब्रह्मण्यदेवो दीनानामुद्धारकरणक्षमां। कृष्णः कमलपत्राक्ष कृष्णः कमललोचनं। कृष्णः कामि सदा कृष्ण समस्तप्रियकारकं। नन्दो नन्दो महानन्दी मादो मादनकक्किली। मिली हिली गिली गोली गोलो गोलालयोङ्गली। गुग्गुली मारकी शाखी वटः पिपलकः कृतिं। म्लेच्छः कालहर्ता च यशोदा यश एव च। अच्युतः केशवो विष्णुर्हरिसत्यो जनार्दनं। हंसो नारायणो नीलो लीनो भक्तपरायणं। जानकी वल्लभो रामो विरामो विघ्ननाशनं। सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधि। समुद्रोऽब्धिरकूपारः पारावारसरित्पति। गोकुलानन्दकारी च प्रतिज्ञा परिपालकं। सदा राम कृपा रामो महारामो धनुर्धर। पर्वतः पर्वताकारो गयो गेयो द्विजप्रिय। कम्बलश्वातरो रामो रामायण प्रवर्तक। द्योर्दिवो दिवासे दिव्यो भव्यो भावि भयापह। पार्वती भाग्यसहितो भ्राता लक्ष्मी विलासवान्। विलासी साहसी सर्वी गर्वी गर्वितलोचनं। मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तक। यमो यमारिर्यमनो यामी याम विधायक। बंसुली पांसुली पांशु पाण्डुरर्जुनवल्लभ। ललिता चंद्रिका माली माली मालाम्बुजाश्रयः। अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिप्रभुं। मणिर्दिनमणिश्चैव केदारो बदरीश्रय। बदरीवनसम्प्रीतो व्यासः सत्यवती सुतम्। अमरारिनिहन्ता च सुधा सिन्धुर्विधूदयं। चन्द्रो रविशिवशूली चक्री चैव गदाधरं। श्रीकर्ता श्रीपतिश्रीधः श्रीदेवो देवकी सुतं। श्रीपतिः पुण्डरीकाक्ष पद्मनाभो जगत्पति। वासुदेवो प्रमेयात्मा केशवो गरुडध्वज। नारायणः परं धामं देवो देवो महेश्वर। चक्रपाणिः कलापूर्णो देववेद्यो दयानिधि। भगवान् सर्वभूतेशो गोपालः सर्वपालक। अनन्तो निर्गुणो नित्यो निर्विकल्पो निरञ्जनं। निराधारो निराकारो निराभासो निराश्रयः। पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरं। क्षणावनि सार्वभौमो वैकुण्ठो भक्तवत्सल। विष्णुर्दामोदरकृष्णो माधवो मथुरापतिं। देवकी गर्भसम्भूतो यशोदावत्सलो हरिं। शिवः शङ्कर्षणः शम्भुभूतनाथो दिवस्पतिं। अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रव। निर्वाणनायको नित्यो नीलजीमुतसन्निभ। कलाक्षयश्च सर्वज्ञः कमलारूपतत्पर। ऋषिकेश पीतवासो वसुदेव प्रियात्मज नन्दगोपकुमारार्यो नवनीताशन प्रभु पुराणपुरुषश्रेष्ठ शङ्खपाणिश्वविक्रमाम् अनिरुद्धश्चक्ररथ शार्ङ्गपाणिश्चतुर्भुज गदाधरश्रार्तिघ्नो गोविन्दो नन्दकायुध वृन्दावनचरशौरिर्वेणुवाद्यविशारद तृणाव्रतान्तको भीमशाहसो बहुविक्रमं शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंहारी पूतनारीर्नृकेशरी पितामहो गुरुसाक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुप्राज्ञो प्रतर्क्य स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरशान्तो जगद्गुरु अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरु क्षीराब्धिशयनो धाता लक्ष्मीमान् लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मथसौन्दर्यो जगन्मोहनविग्रह मन्दस्मिततमो गोपो गोपिकापरिवेष्टितः फुल्लारविन्दनयनश्चाणुरान्ध्रनिषूदनम् इन्दीवरदलश्यामो बर्हावतंसकः मुरलीनिनादाह्लादो दिव्यमालाम्बराश्रयः सुकपोलयुगः शुभ्रुयुगलसुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवाञ्छुभलक्षणं पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमं कलङ्करहितः शुद्धो दुष्टशत्रुनिर्बहणः किरीटकुण्डलधर कटकाङ्गदमण्डित मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रह गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभव गोपनारिप्रियो दान्तो गोपीवस्त्रापहारक शृङ्गारमूर्तिश्रीधामा तारको मूलकारणं सृष्टिसंरक्षणोपाय क्रूरासुरविभञ्जन नरकासुरसंहारी मुरारिर्वैरिमर्दन आदितेयप्रियो दैत्य भीकरश्चेन्दुशेखर जरासन्धकुलध्वंसी कंसारातिषु विक्रम पुण्यश्लोककीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवती प्रिय मित्रवृन्दाग्नजिति लक्ष्मणां समुपासित सुधाकरसुकुले जातोऽनन्तप्रबलविक्रमं सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थित भद्रासूर्यसुतानाथो लीलामानुषविग्रह सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकं वेदान्तवेद्यः संवेद्यो वैद्यो ब्रह्माण्डनायक गोवर्धनधरो नाथः सर्वजीवदयापरं मूर्तिमान् सर्वभूतात्मा अर्थत्राणपरायणं सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारद षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धर महानुभावः कैवल्यदायको लोकनायक आदिमध्यान्तरहित शुद्धसात्विकविग्रह असमान समस्तात्मा शरणागतवत्सल उत्पत्तिस्थितिसंहारः कारणं सर्वकारणं गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रह विश्वक्षेण सत्यसन्धः सत्यवाक् सत्यविक्रमः सत्यव्रतः सत्यरतः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभव भक्तिवश्यो गुणातीत सर्वैश्वर्यप्रदायक दमघोषशुतद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्य कौरवान्वयनाशनं कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसारथि नरसिंहो महावीरः स्तम्भजातो महाबल प्रह्लादवरदः सत्यो देवपूज्यो भयङ्कर उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदस्वामी सर्वदेवनमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथो जयी अव्याहतबलैश्वर्यसम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगिरत्पङ्कजावासो योगमायासमन्वितः नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनःप्राणसाक्षिचेतप्रसादक सूक्ष्मसर्वगतो देहि ज्ञानदर्पणगोचरः तत्त्वत्रयात्माको व्यक्तकुण्डलीसमुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः। श्रीनिवास सदानंदो विश्वमूर्तिर्महाप्रभु। सहस्रशीर्षः पुरुषः सहस्राक्ष सहस्रपाद। समस्त भुवनाधार समस्त प्राणरक्षक। समस्त सर्वभावज्ञो गोपिका प्राणवल्लभ। नित्योत्सवो नित्यशौख्यो नित्यश्रीर्नित्यमङ्गल। व्यूहार्चितो जगन्नाथ श्रीवैकुण्ठपुराधिप। पूर्णानन्दगणीभूतो कोपवेशोधरो हरि। कलापकुसुमश्यामः कोमलशान्तविग्रह। गोपाङ्गनाव्रतोऽनन्तो वृन्दावनसमाश्रय। वेणुवारदतः श्रेष्ठां देवानां हितकारकः। बालक्रीडासमासक्तो नवनीतस्य तस्कर। गोपालकामिनीजारश्चौरजारिशिखामणि। परञ्ज्योतिः पराकाशः परावासः परिस्फुट। अष्टदशाक्षरो मन्त्रो व्यापको लोकपावनम्। सप्तकोटिमहामन्त्रशेखरो देवशेखर। विज्ञानज्ञानसन्धानस्तेजो राशिजगत्पति। भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रह। भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायक। भक्ताधीनमना पूज्यो भक्तलोकशिवङ्कर। भक्ताभीष्टप्रदः सर्वभक्ताघौघनिर्क्रन्तनः। अपार करुणा सिन्धुर्भगवान् भक्ततत्परः। इति श्रीगोपालसहस्रनामस्तोत्रम्। श्रीकृष्णार्पणमस्तु। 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 श्री गोपाल सहस्र नाम के उपरांत भगवान को पुष्प अर्पण करें, आरती करें और पुष्पांजलि करके क्षमा याचना करते हुए भगवान की सादर मन से परिक्रमा करते हुए भगवान से प्रार्थना करें और भगवान को कोटि कोटि शहवंदन प्रणाम करें। जय श्री राधे।